हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं उत्तीर्यस्वजातवेदो भग्नं निरृतिं मम अशोकष्टमह्यमावह जीवनं च दिशो दिशा दीपं प्रज्वाल्य दीपदेवताभ्यो नमः सर्वोपचारपूजार्थे नमस्कारान् समर्पयामि ॐ ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् देवीं वागविडगयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्देशमूर्जन्तुहानाथे निर्वाकस्मानुपसुस्तुतैतु अयं मुहूर्तस्तु मुहूर्तोऽस्तु यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संस्मरणात् पुंसां सर्वतो जयमङ्गलम् तदेव लग्नं सुदं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेवेन्द्रियगुं स्मरामि यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीहृदयोद्बोधध्रुवानीधर्मधर्ममा स्वदे सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजन्नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां पुरस्तेषां परापरः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः कालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रदेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः श्रीपुरन्दराभ्यां नमः अरुन्धदेवशिष्ठाभ्यां नमः श्रीसीतारामाभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः एतत्कर्माङ्गदेवताभ्यो नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः ॐ विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः ॐ श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः ॐ सङ्कर्षणाय नमः वासुदेवाय नमः ॐ प्रद्युम्नाय नमः अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः मथोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः ॐ उपेन्द्राय नमः ॐ हरये नमः श्रीकृष्णाय नमः उत्तिष्ठन्तु भूतविशाखाः ये ते भूमिभारकाः एतेषामविरोधेनां ब्रह्मकर्मसमारभे प्राणायामे विनियोगः ब्रह्मभूर्भुवस्सुवरोम् शुभाभ्युदयार्थं च शुभे शोभने मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोदक्षिणदिग्भागे श्रीशैलस्य वायव्योत्तरदेशे कृष्णागोदावर्योर्मध्यदेशे श्रीभुवनेश्वरी देवालये समस्तदेवतां ब्राह्मण हरिहरसन्निधौ ब्रह्मणः द्वितीयपदार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन स्वस्ति श्री प्लवनाम संवत्सरे उत्तरायणे हेमन्त्रयो पौष्यमासे कृष्णपक्षे त्रयोदश्यां भानुवासरे पूर्वाषाढनक्षत्रे हर्षणयोगे वरिजकरणे एवं विशेषविशिष्टायां शुभर्तौ
अस्मिन् देशे स्थितानां ब्राह्मणानां सर्ववर्णानां सर्वेषां भक्तजनानां च सर्वोपद्रवशान्त्यर्थं राजराष्ट्रग्रामयजमानार्चक आचार्य साचकपरिचारकाभिवृद्ध्यर्थं श्री भुवनेश्वरी बगलामुखे दुर्गा महाविद्यादेवी प्रीत्यर्थं श्री क्षिप्रगणपति अभयाञ्जनेय स्वामी भुवनेश्वरी सहिता श्री बगलामुखी दुर्गा महाविद्यादेवी प्रीत्यर्थं यजमानस्य कौण्डिन्यसगोत्रोद्भवस्य गङ्गाधरराव शर्मनामधेयस्य धर्मपत्न्या ललितादेवी नामधेयायाः सकुटुम्बस्य हरितसगोत्रोद्भवस्य वेङ्कटेश्वर शर्मनामधेयस्य धर्मपत्न्या पुष्पलतानामधेयायाः सकुटुम्बस्य श्रीवत्ससगोत्रोद्भवस्य बाबाराम शर्मनामधेयस्य धर्मपत्न्या तारानामधेयायाः सकुटुम्बस्य वसुरगोत्रोद्भवस्य चक्रवाणनामधेयस्य धर्मपत्न्या चन्दनानामधेयायाः सकुटुम्बस्य कुत्ससगोत्रोद्भवस्य चन्द्रशेखरराव नामधेयस्य धर्मपत्न्या हैमावती नामधेयायाः सकुटुम्बस्य वसुरगोत्रोद्भवस्य गिरिधरनामधेयस्य धर्मपत्न्या राधिका नामधेयायाः सकुटुम्बस्य जवरग्निगोत्रोद्भवस्य माधवराव नामधेयस्य धर्मपत्न्या माधवी नामधेयायाः सकुटुम्बस्य गौजमहर्षिगोत्रोद्भवस्य चन्द्रशेखर नामधेयस्य धर्मपत्न्या विजयलक्ष्मी नामधेयायाः सकुटुम्बस्य सुवर्णसगोत्रोद्भवस्य सारङ्गाचार नामधेयस्य धर्मपत्न्या चन्द्रकला नामधेयायाः सकुटुम्बस्य पवनमहर्षिगोत्रोद्भवस्य वीरेशलिङ्गं नामधेयस्य धर्मपत्न्या विजयलक्ष्मी नामधेयायाः सकुटुम्बस्य बुद्धवर्गोत्रोद्भवस्य चन्द्रराव नामधेयस्य धर्मपत्न्या लक्ष्मी नामधेयायाः सकुटुम्बस्य वसुरगोत्रोद्भवस्य सत्यनारायण नामधेयस्य धर्मपत्न्या श्रीशा नामधेयायाः सकुटुम्बस्य वसुरगोत्रोद्भवस्य नवीन नामधेयस्य धर्मपत्न्या सौजन्या नामधेयायाः सकुटुम्बस्य काश्यपसगोत्रवती श्यामला नामधेयवती सपुत्रस्य तेजा नामधेयस्य कणवसगोत्रोद्भवस्य प्रशान्त नामधेयस्य धर्मपत्न्या तन्मयी नामधेयायाः सकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य वेणुमाधव नामधेयस्य धर्मपत्न्या शैलजा नामधेयायाः सकुटुम्बस्य जेठे पठान् पट्वारि गर्गगोत्रोद्भवस्य तुलजाराम नामधेयस्य धर्मपत्न्या अनिता नामधेयायाः सकुटुम्बस्य विनकुलगोत्रोद्भवस्य श्रीनिवास नामधेयस्य धर्मपत्न्या लक्ष्मी नामधेयायाः सकुटुम्बस्य श्रीक्षेत्रगोत्रोद्भवस्य नागेश्वरराव नामधेयस्य धर्मपत्न्या सन्तोषा नामधेयायाः सकुटुम्बस्य गूर्गण्डिगोत्रोद्भवस्य पुरुषोत्तमराव नामधेयस्य धर्मपत्न्या विनीला नामधेयायाः सकुटुम्बस्य चन्दूरगोत्रोद्भवस्य विक्रमरेड्डी नामधेयस्य धर्मपत्न्या अवनिजा नामधेयायाः सकुटुम्बस्य कौण्डिन्यसगोत्रोद्भवस्य राधाकृष्णशर्मा नामधेयस्य धर्मपत्न्या स्वरूपा नामधेयायाः सकुटुम्बस्य मुङ्गिलगोत्रोद्भवस्य एल्लै नामधेयस्य धर्मपत्न्या राजेश्वरी नामधेयायाः सकुटुम्बस्य आरविलगोत्रोद्भवस्य वेङ्कटरामाराव नामधेयस्य धर्मपत्न्या रेखा नामधेयायाः सकुटुम्बस्य अपारगोत्रोद्भवस्य वीरुनायक नामधेयस्य धर्मपत्न्या रमादेवी नामधेयायाः सकुटुम्बस्य वसुरगोत्रोद्भवस्य नरसरी नामधेयस्य धर्मपत्न्या स्वरूपा नामधेयायाः सकुटुम्बस्य तिम्बालगोत्रोद्भवस्य प्रभाकरराव नामधेयस्य धर्मपत्न्या सरस्वती नामधेयायाः सकुटुम्बस्य वसुरगोत्रोद्भवस्य दिशिविशिनै नामधेयस्य धर्मपत्न्या मञ्जुला नामधेयायाः सकुटुम्बस्य पश्चिमगोत्रोद्भवस्य रङ्गैः नामधेयस्य धर्मपत्न्या सन्ध्याराणि नामधेयायाः सकुटुम्बस्य भृगुमहर्षिगोत्रोद्भवस्य सुरेन्द्रनामधेयस्य धर्मपत्न्या पद्मा नामधेयायाः सकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य शिवकृष्णमोहन नामधेयस्य धर्मपत्न्या सौजन्या नामधेयायाः सकुटुम्बस्य तोडकुलगोत्रोद्भवस्य वीरगोपाल नामधेयस्य धर्मपत्न्या प्रियङ्का नामधेयायाः सकुटुम्बस्य वसुरगोत्रोद्भवस्य मोहन रेड्डी नामधेयस्य धर्मपत्न्या रवीना नामधेयायाः सकुटुम्बस्य शनकलगोत्रोद्भवस्य श्रीधर रेड्डी नामधेयस्य धर्मपत्न्या राज्यलक्ष्मी नामधेयायाः सकुटुम्बस्य तिलकगोत्रोद्भवस्य सुधाकरराव नामधेयस्य धर्मपत्न्या विनोदादेवी नामधेयायाः सकुटुम्बस्य
अक्षन्तलगोत्रोद्भवस्य अनिलकुमारनामधेयस्य धर्मपत्न्या स्वप्नानामधेयायाः सकुटुम्बस्य एडुवाकुलगोत्रोद्भवस्य रवीन्द्रनामधेयस्य धर्मपत्न्या श्वेतानामधेयायाः सकुटुम्बस्य विभिर्जटगोत्रोद्भवस्य रविकुमारनामधेयस्य धर्मपत्न्या ज्योतिनामधेयायाः सकुटुम्बस्य निलकटगोत्रोद्भवस्य महेन्द्ररामनामधेयस्य धर्मपत्न्या मालतीनामधेयायाः सकुटुम्बस्य असुरगोत्रोद्भवस्य प्रवेशकुमारनामधेयस्य धर्मपत्न्या सुचितानामधेयायाः सकुटुम्बस्य कुमारगोत्रोद्भवस्य श्रीनिवासरामनामधेयस्य धर्मपत्न्या लक्ष्मीनामधेयायाः सकुटुम्बस्य यनुगुरुगोत्रोद्भवस्य कोण्डलरेड्डिनामधेयस्य धर्मपत्न्या शैलजानामधेयायाः सकुटुम्बस्य पुच्छकुलगोत्रोद्भवस्य राजेशकुमारनामधेयस्य धर्मपत्न्या रवलीनामधेयायाः सकुटुम्बस्य यादवगोत्रोद्भवस्य वंशीधरनामधेयस्य धर्मपत्न्या अनितानामधेयायाः सकुटुम्बस्य उकुनलगोत्रोद्भवस्य रामरेड्डिनामधेयस्य धर्मपत्न्या सरितानामधेयायाः सकुटुम्बस्य असुरगोत्रोद्भवस्य लक्ष्मीनरसैनामधेयस्य धर्मपत्न्या पद्मावतीनामधेयायाः सकुटुम्बस्य मुद्दुलगोत्रोद्भवस्य भूपालरेड्डिनामधेयस्य धर्मपत्न्या सुनीतानामधेयायाः सकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य श्रवणकुमारनामधेयस्य धर्मपत्न्या सुनीतानामधेयायाः सकुटुम्बस्य आत्रेयगोत्रोद्भवस्य श्रीनिवासरामशर्मनामधेयस्य धर्मपत्न्या कल्याणिनामधेयायाः सकुटुम्बस्य पुण्यबालगोत्रोद्भवस्य भूमिरेड्डिनामधेयस्य धर्मपत्न्या स्रवन्तीनामधेयायाः सकुटुम्बस्य शिवगोत्रोद्भवस्य सुगन्धरनामधेयस्य धर्मपत्न्या अनितानामधेयायाः सकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य मोहनरावनामधेयस्य धर्मपत्न्या शोभारामनामधेयायाः सकुटुम्बस्य पवनमहर्षिगोत्रवती श्रीलक्ष्मीनामधेयवती सपुत्रस्य शशीनामधेयस्य धर्मपत्न्या शशीनामधेयस्य सपुत्रिकस्य हंसिकानामधेयायाः सकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य श्रीनिवासनामधेयस्य धर्मपत्न्या रमादेवीनामधेयायाः सकुटुम्बस्य काशीवसगोत्रोद्भवस्य वेङ्कटेशनामधेयस्य धर्मपत्न्या शोभारामनामधेयायाः काशीवसगोत्रोद्भवस्य वेङ्कटेशनामधेयस्य धर्मपत्न्या सन्तोषिनीनामधेयायाः सकुटुम्बस्य भिक्षुमहर्षिगोत्रोद्भवस्य प्रवीणकुमारनामधेयस्य धर्मपत्न्या पूर्णिमानामधेयायाः सकुटुम्बस्य पुनगशगोत्रोद्भवस्य कृष्णमूर्तिनामधेयस्य धर्मपत्न्या कन्याकुमारीनामधेयायाः सकुटुम्बस्य अक्षयऋषिगोत्रोद्भवस्य वेणुनामधेयस्य धर्मपत्न्या समतानामधेयायाः सकुटुम्बस्य अक्षयऋषिगोत्रोद्भवस्य शिवानामधेयस्य धर्मपत्न्या सकुटुम्बस्य अक्षयऋषिगोत्रोद्भवस्य प्रवीणनामधेयस्य धर्मपत्न्या नीरजानामधेयायाः सकुटुम्बस्य अक्षयऋषिगोत्रोद्भवस्य शरत्कुमारनामधेयस्य धर्मपत्न्या ज्योत्स्नानामधेयायाः सकुटुम्बस्य व्यासमहर्षिगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य धर्मपत्न्या रजनीनामधेयायाः सकुटुम्बस्य मौद्गल्यसगोत्रोद्भवस्य सूर्यनारायणशर्मनामधेयस्य धर्मपत्न्या सुपलक्ष्मीनामधेयायाः सकुटुम्बस्य हरितसगोत्रोद्भवस्य नागप्रभाकरशास्त्रिनामधेयस्य धर्मपत्न्या कवितानामधेयायाः सकुटुम्बस्य पामुलगोत्रोद्भवस्य अशोकरेड्डिनामधेयस्य धर्मपत्न्या कलावतीनामधेयायाः सकुटुम्बस्य असुरगोत्रोद्भवस्य सारङ्गपालनामधेयस्य धर्मपत्न्या विजयलक्ष्मीनामधेयायाः सकुटुम्बस्य वेपालगोत्रोद्भवस्य गोवर्धनरेड्डिनामधेयस्य धर्मपत्न्या रजितानामधेयायाः सकुटुम्बस्य विपर्लगोत्रोद्भवस्य प्रशान्तरावनामधेयस्य धर्मपत्न्या नमतानामधेयायाः सकुटुम्बस्य विपर्लगोत्रोद्भवस्य प्रज्ञानामधेयस्य धर्मपत्न्या श्वेतानामधेयायाः सकुटुम्बस्य विपर्लगोत्रोद्भवस्य पवित्रनामधेयस्य धर्मपत्न्या अर्पितानामधेयायाः सकुटुम्बस्य रेचर्लगोत्रोद्भवस्य किशनरावनामधेयस्य धर्मपत्न्या श्रीलतानामधेयायाः सकुटुम्बस्य शरकुलगोत्रोद्भवस्य पूर्णचन्द्रनामधेयस्य धर्मपत्न्या श्वेतानामधेयायाः सकुटुम्बस्य भगवान्नगोत्रोद्भवस्य गणपतिरेड्डिनामधेयस्य धर्मपत्न्या पद्मजानामधेयायाः सकुटुम्बस्य विजुगोलगोत्रोद्भवस्य श्रीनिवासनामधेयस्य धर्मपत्न्या अनितानामधेयायाः सकुटुम्बस्य काशीवसगोत्रोद्भवस्य प्रकाशनामधेयस्य धर्मपत्न्या सुधानामधेयायाः सकुटुम्बस्य पैपालगोत्रोद्भवस्य रामुलुनामधेयस्य धर्मपत्न्या सुजातानामधेयायाः सकुटुम्बस्य लोहितसगोत्रोद्भवस्य शरच्चन्द्रनामधेयस्य धर्मपत्न्या
हर्षिता नामधेयायाः स्वकुटुम्बस्य काश्यपसगोत्रोद्भवस्य प्रवीणकुमारनामधेयस्य धर्मपत्न्या स्वप्ना नामधेयायाः स्वकुटुम्बस्य कुङ्कुरोलगोत्रोद्भवस्य धनुञ्जयर्विनामधेयस्य धर्मपत्न्या स्वर्णलता नामधेयायाः स्वकुटुम्बस्य शतलगोत्रोद्भवस्य वीरवेङ्कटसत्यानारायणनामधेयस्य धर्मपत्न्या वेङ्कटवारनामधेयायाः स्वकुटुम्बस्य चण्डीश्वरगोत्रोद्भवस्य सुधाकरनामधेयस्य धर्मपत्न्या गीतानामधेयायाः स्वकुटुम्बस्य पिम्बालगोत्रोद्भवस्य वेङ्कटसायप्रसादनामधेयस्य धर्मपत्न्या भवानीनामधेयायाः स्वकुटुम्बस्य रेतलगोत्रोद्भवस्य अभिषेकनामधेयस्य यशस्विनी नामधेयायाः स्वकुटुम्बस्य सात्वाणिगोत्रोद्भवस्य श्रीनिवासनामधेयस्य धर्मपत्न्या संध्यानामधेयायाः स्वकुटुम्बस्य हरिदसगोत्रोद्भवस्य गुण्डयनामधेयस्य धर्मपत्न्या उषारायनामधेयायाः स्वकुटुम्बस्य आत्रेयसगोत्रोद्भवस्य राजन्नशर्मनामधेयस्य धर्मपत्न्या भवानीनामधेयायाः स्वकुटुम्बस्य गोविन्दमहर्षिगोत्रोद्भवस्य सम्मयनामधेयस्य धर्मपत्न्या सुधारायनामधेयायाः स्वकुटुम्बस्य चेतुलगोत्रोद्भवस्य राकेशरेड्डिनामधेयस्य धर्मपत्न्या सुलतानामधेयायाः स्वकुटुम्बस्य पैलबालगोत्रवती विजयलक्ष्मीनामधेयवती पैलबालगोत्रवती वैष्णवीनामधेयवती पैलबालगोत्रोद्भवस्य चेतननामधेयस्य कौशिकसगोत्रोद्भवस्य राजवर्धननामधेयस्य धर्मपत्न्या हैमावतीनामधेयायाः स्वकुटुम्बस्य वस्तुरगोत्रोद्भवस्य किरणकुमारनामधेयस्य धर्मपत्न्या कीर्तिनामधेयायाः स्वकुटुम्बस्य कुरुमिलगोत्रोद्भवस्य मोहनरेड्डिनामधेयस्य धर्मपत्न्या पद्मानामधेयायाः स्वकुटुम्बस्य मोरकुलगोत्रोद्भवस्य सत्यप्रकाशनामधेयस्य धर्मपत्न्या सरितानामधेयायाः स्वकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य गोपालशर्मनामधेयस्य स्वकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य श्रीनिवासनामधेयस्य धर्मपत्न्या समतानामधेयायाः स्वकुटुम्बस्य गुरुजारगोत्रोद्भवस्य रविशङ्करनामधेयस्य धर्मपत्न्या शालिनीनामधेयायाः स्वकुटुम्बस्य चन्दलोलगोत्रोद्भवस्य नितिन्नामधेयस्य स्वकुटुम्बस्य यानकुलगोत्रोद्भवस्य वेङ्कटरेड्डिनामधेयस्य धर्मपत्न्या कवितानामधेयायाः स्वकुटुम्बस्य इनुकुलगोत्रोद्भवस्य नारायणनामधेयस्य धर्मपत्न्या सुभद्रानामधेयायाः स्वकुटुम्बस्य गविचर्मगोत्रोद्भवस्य मोहनरेड्डिनामधेयस्य धर्मपत्न्या स्वप्नानामधेयायाः स्वकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य माणिक्यरावनामधेयस्य धर्मपत्न्या सुमलतानामधेयायाः स्वकुटुम्बस्य मुद्दुनलगोत्रवती मणिम्मानामधेयवती सपुत्रस्य अरुणरेड्डिनामधेयस्य स्वकुटुम्बस्य कौण्डिन्यसगोत्रोद्भवस्य रवीन्द्रशर्मनामधेयस्य धर्मपत्न्या तुलसीनामधेयायाः स्वकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य श्यामकुमारनामधेयस्य धर्मपत्न्या सुमलतानामधेयायाः स्वकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य दशरथरामयशर्मनामधेयस्य धर्मपत्न्या सरोजादेवीनामधेयायाः स्वकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य सोमेश्वरशर्मनामधेयस्य धर्मपत्न्या गायत्रीनामधेयायाः स्वकुटुम्बस्य श्रीवत्सगोत्रवती सीतालक्ष्मीनामधेयवती स्वकुटुम्बस्य हरितसगोत्रोद्भवस्य रामोबन्धुरकरनामधेयस्य धर्मपत्न्या ललितानामधेयायाः स्वकुटुम्बस्य वीरमानमहर्षिगोत्रोद्भवस्य रमेशनामधेयस्य धर्मपत्न्या श्रीदेवीनामधेयायाः स्वकुटुम्बस्य अंदर కూడా అనుకోండి अस्माकं सह कुटुंबानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं श्रुति स्मृति पुराणोक्त फल सिद्ध्यर्थं क्षिप्रगणपति अभयांजनेय स्वामी भुवनेश्वरी देवी सहिता बगलामुखी वनदुर्गा महाविद्या देवी अनुग्रह प्रसाद सिद्ध्यर्थं सर्वकार्येषु अखंड विजय सिद्ध्यर्थं श्री क्षिप्रगणपति अभयांजनेय स्वामी विरूपाक्ष स्वामी श्री भुवनेश्वरी बगलामुखी दुर्गा महाविद्या देवतामुद्दिश्य तत्तदेवता प्रीत्यर्थं पुष्यमासोत्सवांगा अन्योन्य ब्राह्मण सहायेन गणपति नवग्रह पंचसोक्तपूर्वक भुवनेश्वरी बगलामुखी दुर्गा महाविद्या
हवनाख्यं कर्म करिष्यमानस्तरङ्गत्वेन लोककल्याणार्थं कर्म करिष्यमानस्तरङ्गत्वेन तदादौ शुद्ध्यर्थं बुद्ध्यर्थं शान्त्यर्थमभ्युदयार्थं च महाजनैः सह कर्मणः पुण्यः वाचनं करिष्ये आदौ निर्विघ्नेन समाप्त्यर्थं श्रीमहागणाधिपतिपूजां करिष्ये तदङ्ग कलशाराधनं करिष्ये कलशं गन्धपुष्पाक्षरैरभ्यस्या అందరూ కూడా మనసులో గణపతికి నమస్కారం చేసుకుంటూ ఉండండి कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले रत्नस्थितो ब्रह्मा मध्ये मातृगणस्पदाः वक्षौ सागराः सर्वे सप्तद्वीपाः सुन्दरा ऋग्वेदोऽथ यजुर्वेदः सामवेदोऽथर्वणः अङ्गैश्चतैराः सर्वे कलशामृतसमाश्रिताः ॐ आकलशेषु धावति पवित्रे परिहिच्यते उक्थैर्यज्ञेषु वर्धते आपो वा इदं सर्वं विश्वा भूतानि यावः प्राणावापः पशवः आपो नमापो मृतमापः सम्राडापो विराडापस्मराडापश्छन्दापस्यापो ध्योदेवस्यापो यलोकस्यापसत्यमापः सर्वा देवता आपो भूर्भुवस्वरावपूम् गंगे यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी योजनेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी च विख्याताः पञ्चगङ्गाः प्रकीर्तिताः आयान्तु श्रीमहागणाधिपतिपूजार्थम् అందరూ కూడా మమ అనుకోండి యజమానస్య ధృతక్షేకారకాः కలశోరకేణ పూజా ద్రవ్యాన్ని సంప్రోక్ష్య देवं संप्रोक्ष्य आत्मानं च संप्रोक्ष्य अपवित्रः पवित्रो वा सर्वावस्थाङ्गतो विवा यस्मरेत् पुण्डरीकाक्षं समाह्यां छन्दरश्रुतिः ॐ असनीते पुनरस्मादचक्षः परः प्राणमिह नो देहि भोगम् योगपश्येमसूर्यमुच्चरं तमनपदे प्रणयानस्वस्ति अमृतं वै प्राणामृतमापः प्राणामेव यथा स्थानमुपह्वयति अस्मिन् भोगे फले ॐ भूर्भुवस्सवः गणपतिं साङ्गं समायुधं सवाहनं सशक्ति पत्नी पुत्रपरिवारसमेतं गणपतिमावाहयामि स्थापयामि पूजयामि स्थिरो भव करतो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु ध्यानम् ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमिश्रहस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः श्रीरसायनम् सयुज्यनेन सविशाखजन्मना समुप्रैर्वागं भरतेधनामृभिः देवानां यः पितरमाविनासरिश्रद्धामना हविषा ब्रह्मणस्पतिं श्रीमहागणाधिपतये नमः ध्यायामि आवाहयामि रत्नसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकस्नानम् ॐ आपोहिष्ठानयोः वस्तान ऊर्जेरधाजना महेरणाय चक्षसे योगशिवरमोरसस्तस्य भावयदेहनः उषतीरिव मातरः तस्मारङ्गमामनो यस्य क्षयानयजनथ आपो जनयथा जनः नमो गणेभ्यो गणपतिभ्यश्च वो नमः श्रीमहागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ अभिवस्त्रासनान्यर्षाभिधेनो सुदघाः पूयमानः अभिचन्द्रावर्तमेनो हिरण्याभ्यश्वान् रथिनो देवसोम श्रीमहागणाधिपतये नमः वस्त्रयुग्मं समर्पयामि धारणानन्तरम् आचमनीयं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्रियं पदं च शुभ्रं यज्ञोपवीतं बलमस्तु देयः श्रीमहागणाधिपतये नमः यज्ञोपं समर्पयामि यज्ञोपवीतधारणानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ गन्धद्वारान्तराधरुजानित्यपुष्टाङ्गरेषिणीम् ईश्वरीकुं सर्वभूतानां तामिहोपह्वये श्रियं श्रीमहागणाधिपतये नमः श्रीगन्धं समर्पयामि आयनेते परायने दूर्वारोहन्तु पुष्पिणीः तदाश्च पुण्डरीकानि समुद्रस्य गृहाणि श्रीमहागणाधिपतये नमः सुगन्धपरिमल द्रव्याणि समर्पयामि पुष्पैः पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ गणाधिपाय नमः ॐ धूमकेतवे नमः ॐ जनाध्यक्षाय नमः ॐ भाजन्द्राय नमः ॐ गजाननाय नमः
ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः श्रीमहागणाधिपतये नमः नानाविध परिमलपत्रपुष्पाणि समर्पयामि धूपम् वनस्पत्यनुभवैर्दिव्यैर्नानागन्धैः सुसंयुतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूर्वसधूर्वधूर्वन्दं धूर्वदयोस्मान् धूर्वदिदं धूर्वयं वयं धूर्वामस्तं देवानामसि श्रीमहागणाधिपतये नमः धूपमाघ्रापयामि प्रत्यक्ष दीपं दर्शयामि उद्दीप्य स्वगादवेदो वर्धनं निर्दोत्यं मम अशोकश्च मह्यमावह दीपं च दिशो दिशा दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं गायत्र्याभिः प्रोक्ष्य या फलनेर्या फला पुष्पायाश्च पुष्पिणी बृहस्पतिप्रसूतास्तानो मुञ्छन्त्वगुंहसः मासिमागदृष्टान्युपयन्ति मासिमास्त्यरिग्राह्या गृह्यन्ते मासिमास्त्येव वीर्यं ददति मासान् प्रतिष्ठित्या उपरिष्ठान् मासान् दृष्टान्युपयन्ति तस्मादुपरिष्ठादोषधय फलं गृह्णन्ति श्रीमहागणाधिपतये नमः ततस्थापित निवेदनं समर्पयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताङ्गधानमसि उत्तरापोषणं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि ताम्बूलम् ऊगीवरैर्सकर्पूरैर्नागवल्लीरैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यताम् हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोः अनन्तपुनीयपरतम् अतः शान्तिं प्रयच्छ मे हिरण्यरोमस्व हिरण्यधन्द्रगवान्नवात्सेर्हिरण्यवर्णः हिरण्ययात्मरियोने वृषद्याना हिरण्यमानदत्यन्नमस्मै श्रीमहागणाधिपतये नमः दक्षिणसैल ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि मङ्गलनीराजनम् ओम सम्राजं च विराजं चाभिश्रीनिजानो गृहे लक्ष्मीराष्ट्रस्य जामुखे दजामासकं दजामसि मानोहिंसीत्यादवे दुर्गामश्वं पुरुषं जगतो अभिप्रदक्षिणाकैः श्रिया मा परिपादया हिरण्यपात्रं मधोः पूर्णं ददाति मधव्यमसानीति एकधा ब्रह्मण उपहरति एकधैर्यजमानः दधाति श्रीमहागणाधिपतये नमः नीराजनं दर्शयामि नीराजनानन्तरम् आचमनीयं समर्पयामि नमस्करोमि गणेश भगवान् की मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरामतं सकं विनाशिनोपरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नकाशुभाशुनाशकं नमामि तं विनायकम् न ते करातिथीकरं नमोदिताकभास्करं न वत्सुरारिनिर्जरं न ताधिकारदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतलोदरं वरं वने भवक्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्करम् अकिञ्चनात्तिमार्जनं चिरन्तनोक्तिभाजनं पुरादिपूर्वनन्दनं सुरादिगर्वचर्वनम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् हितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योन्महं प्रजल्पति प्रभातके हृदिस्परं गणेश्वरम्
अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमक्षुपैः सूचिरात् ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् नमो व्रातपदये नमो गणपतये नमः प्रमथपदये नमस्ते स्तम्भोदरायै गणन्दाय विघ्नविनाशिने शिवसुराय श्रीवरदमोत्तये नमो नमः श्रीमहागणाधिपतये नमः सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि यस्य स्मृत्यानि रामोऽप्यरपः पूजाक्रियादिषु यूनं सम्पूर्णदान्यानि सत्यो वन्दे नमच्छिदम् अंदरुडरण्डि मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिप यत्पूजितं मया देव परिपूर्णं तदस्तुते अनेन ध्यान आवाहनाय यथाशक्ति षोडशोपचारपूजया भगवान् सर्वात्मकः सर्वं श्री गणाधिपदेवता सुप्रीतो सुप्रसन्नो वरदो भवतु उत्तरे शुभकर्मण्यविघ्नमस्ति भवन्तो उत्तरे शुभकर्मण्यविघ्नमस्तु अंदरुडरण्डि वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा श्री महागणाधिपतये नमः सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगं हरतमे पापं दूर्वादस्वप्तनाशिनी प्रसादं शिरसा गृह्णामि शतमानं भवशतायः पुरुषश्शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति श्री महागणाधिपति अनुग्रह प्रसाद सिद्धिरस्तु पूर्वोक्तैर्मङ्गलविशेषविशिष्टायां शुभृतौ सङ्कल्पित गणपतिनवग्रह पञ्चसूक्तपूर्वक भुवनेश्वरी बगलामुखी वदुर्गा महाविद्या हवनाख्ये कर्मणि कनादौ शुद्ध्यर्थं बुद्ध्यर्थं शान्त्यर्थमभ्युदयार्थं च महाजनैः सह कर्मणः पुनीयाः वाचनं करिष्ये ओम महीभ्यो प्रतिवेदनमिमं यज्ञं निक्षरान् सुकृतानो परिगृहि अभिवस्त्राणासधरान्यर्षाभिधेनो सुरधाः पूजमानाः अभिचन्द्रावर्तवेनो हिरण्याभ्यश्वाः दधनो देवसोमा ओषधयः सम्वनं देशोमेन सह राज्ञाः यस्मै करोति ब्राह्मणस्तगुं राजन् पालयामसि आकलशेषु धावरि पवित्रे परिहृत्स्यते उक्थैर्यज्ञेषु वर्धते ओम इमं मे गंगे यमुने सरस्वतशतुद्रस्तोमकं सजतापरश्मया असिग्नया प्रप्रथेजस्तयार्चीकीये शमक्या धृजोमया अश्वत्थेवो निधनं भग्नेवो वसरिकृता गोभाजलित्येना सरजत्सरपथपूरुषं योपां पुष्पं वेदा पुष्पवान् वृणावान् पशुमान् भवति चन्द्रमावान् पुष्पं पुष्पवान् वृणावान् पशुमान् भवति गन्धद्वारान्तरधर्षाण्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपक्वयेश्वयम् आजने देवराजने दूर्वारोहं पुष्पिनीः पदाष्टमुण्डलीकानि समुद्रस्य गृहायमे हिरण्यरोपस्य हिरण्यसन्द्रकपान्नभात्सेर्हिरण्यवर्णः हिरण्ययात्पर्योनेर्षद्या हिरण्यनाददत्यन्नमस्मै याः फलिनीर्या अफला पुष्पायाश्च पुष्पिनीः बृहस्पतिप्रसूतास्तानो मुञ्छन्त्वगुंहसः ॐ पूर्णातर्विपरावरसुपूर्णा पुनरापरा वस्नेव विक्रीणावः ईशवूर्जगुं शरक्रतो अस्मिन् कलशे ओम इमं मे करणश्वधेहमद्या च प्रणय त्वामवस्य राजके तत्त्वायामि ब्रह्मणा वन्दमानस्तराशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह गोभ्युर्षगं समानमायः प्रमोषीः ॐ भूर्भुवस्वः वरुणमावाहयामि स्थापयामि पूरयामि वरुणाय नमः असुनीते पुनरस्माद्यक्षः प्राणविहनो देवों यो पश्येव सूर्यमुच्चं तमनमने कृणयानस्वस्ति अमृतं वै प्राणामृतमानः प्राणादेव यथा स्थानमपक्वजने वरुणाय नमः ध्यायामि लम्पृथ्वीदत्तात्मने गन्धं समर्पयामि हम आकाशदत्तात्मने वरुणाय नमः पुष्पं समर्पयामि यं वायुदत्तात्मने धूपमाघ्रापयामि यं वायुदत्तात्मने वरुणाय नमः धूपमाघ्रापयामि रं तेजस्तत्त्वात्मने वरुणाय नमः दीपं दर्शयामि अमृतदत्तात्मने अमृतनैवेद्यं समर्पयामि
संसर्वतात्मे ताम्बूलादि सर्वोपचार पूजां समर्पयामि अनया कृतपूजया वर्णसुप्रीणादो संकल्पिता गणपतिनवग्रह पंचसूक्तपूर्वका भुवनेश्वरी बगलामुखी मदर्गा महाविद्याहवनाख्ये कर्मणि कर्मणः पुण्याहं भवन्तो भवन्तो ओम पुण्याहं कर्मणोऽस्तु ओम यत् पुण्यं नक्षत्रं तत्त्वकुर्वेदोपव्यशं यदा वै सूर्यउदेति अथ नक्षत्रं नैति यावत् तत्र सूर्यो गच्छेदो यत्र जघन्यं पश्येदो तावत् कुर्वेद यत्काली स्यात् पुण्याः एव कृते संकल्पिता गणपति नवग्रह पंचसूक्तपूर्वका भुवनेश्वरी बगलामुखी भद्रका महाविद्याहवन कर्मणि कर्मणः स्वस्तिं भवन्तो भवन्तो भोगस्वस्ति कर्मणेस्तु ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु संकल्पिता गणपतिनवग्रह पंचसूक्तपूर्वका भुवनेश्वरी बगलामुखी भद्रका महाविद्या हवनकर्मणि कर्मणः वृद्धिं भवन्तो भवन्तो कर्मरभ्यतान् रथ्यास्तभ्ये नमसो वसत्या विद्मं देवं विद्मधेयन्नोऽस्तु अनुराधानभिषा वर्धयन्तः शतञ्जीवेमिषदस्ववीराः त्रिवै देवानां बुद्धानि त्रिछन्दापुंसि त्रिसमराणि त्रयदिने लोकाः रथ्यामेकरतीर्य येषु लोकेषु प्रतिष्ठति वृद्धिं भवन्तो भवन्तो वृद्ध्यता वृद्धिसमृद्धि नानागोत्राभिवृद्धिरस्तु नानावंशाभिवृद्धिरस्तु शान्तिः पुष्टिस्तुष्टिश्चास्तु शुभकं शुभमस्तु पुनरपि गोब्राह्मणेभ्यः शुभं भवतु सर्वसम्पदस्तु इष्टसम्पदस्तु भगवान् दास्तोष्परिः प्रियतामनि भवन्तो भवन्तो भगवान् दास्तोष्पः प्रियताम् ॐ तेन देवाः पवित्रेण आत्मानं प्रवेशराः तेन सहस्रधारेण पावमान्यः परन्तमा राजावत्यं पवित्रं श्लोक्यामवं निर्णयं तेन ब्रह्मविदो वयं पूरं ब्रह्म महीमहे इन्द्रस्वनीति सहमा पुनादो सोमस्वस्याग्रणस्वमीक्ष्याः यमो राजाः पुराणाभिप्रातमा जातवेदां मोर्जयन्त्यापनादो प्राच्यां दिशि देवा रत्तयो मार्जयन्तां दक्षिणायां दिशि माधाः पितरो मार्जयन्ताम् अपोवस्पृश्या प्रतीत्स्यां दिशि गृहाः पशवो मार्जयन्ताम् उदीत्स्यां दिश्याव औषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञविधर्मार्जयन्ताम् एतेभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानामभ्यः श्रीलक्ष्मीनारायण उमामहेश्वर आदित्यानवग्रह स्वरूपेभ्यः कर्मणः पुण्याः वाचनः मन्त्रजपदक्षिणां मनसोत्साह अर्विदहिरण्यं तुभ्यमहं सम्प्रददे नमः ॐ वास्तोष्पदे प्रदयानि ह्यस्मान् स्वादेशो अनदीपो भवानः यत्ते महे प्रददन्नो निषस्पशन्न एधित्पदेशं जुष्पदे वास्तोष्पदे शिक्मया सकुंसनादे सक्षीमहिर्मया कालोत्याः आभाक्षिमदयो देवरन्नो यूयं पारस्वस्तिभिस्सनानः अमीवः वास्तोष्पदे विश्वारूपाम्यामिषन्नो सखा सशेव एधिनः शुभगुं शुभं स्वस्त्यजनन्तार्क्ष्यवरिष्ठनेमिं महद्घोरं वायुधं देवतानाम् असुरघ्नमिन्द्रसखं समत्सबृहद्यशो नामभवारहेम अगुंहोमितमान्तिरसञ्जयं यस्वस्यात्रेयं मनसा जलाक्ष्यं प्रजनमानश्चरणं प्रपत्ये स्वस्तिसंबाधे शुभयन्नोऽस्तु शिवगुं शिवं शुभगुं शुभम् ఈ విధంగా మనము ఈ పుష్యమాసోత్సవం సందర్భంగా నిర్వహించినటువంటి ప్రతిరోజు ఉదయం బగలాముఖి భద్రకా మహావిద్యా పారాయణము సాయంకాలము రుద్రాభిషేక సందర్భంగా చివరి రోజు మనము హోమం చేసిన సందర్భంగా ఎటువంటి విఘ్నాలు లేకుండా ఉండాలని ఆ గణపతికి మనము షోడశ ఉపచార పూజ చేసుకున్నాము. తర్వాత ఈ స్థలమంతా కూడా శుద్ధి కావడానికని కర్మణ పుణ్యాహ వాచనము అనేటువంటి కార్యక్రమాలు చేసుకున్నాము. ఇప్పుడు రక్షాబంధనం అందరికీ కూడా ఉన్నటువంటి భక్తులకు రక్ష ఇవ్వడం జరుగుతుంది, అది కట్టుకోవాలి. ఇప్పుడు ఆ పూజ జరుగుతుంది. అందరూ కూడా మనసులో ఆ అమ్మవారికి నమస్కారం చేసుకుంటూ ఉండండి. ఓం పూర్వోక్తైవందన విశేష విశిష్టాయాం శుభ్రతో సంకల్పితకర్మణి ఆరోరక్షణార్థం రక్షాబంధనం కరిష్యే. ఓం నమోస్తు సర్వేభ్యో ये गेय पृथिवीमनो ये अंतरिक्षे ये निवेदेभ्यस्तर्वेभ्यो नमः ये दोरोचने दिवो ये गा सूर्यस्य रश्मिषु येषां मक्षुषलः कृतं तेभ्यस्तर्वेभ्यो नमः याविषवो या दधानानान्ये वा वनस्पतिगुम्रणो ये वा पतेषु देवेभ्यस्तर्वेभ्यो नमः. ओं भूर्भुवस्सः अनन्ताय नमः. ध्यायामि न पृथिवीरत्मात्मने गन्धं परिकल्पयामि हम आकाशरत्मात्मने पुष्पं समर्पयामि.
यं वायुत्वात्मने अनन्ताय नमः धूपमाघ्रापयामि यं तेजस्तत्त्वात्मने अनन्ताय नमः दीपं दर्शयामि अमृतत्वात्मने अनन्ताय नमः अमृतनैवेद्यं समर्पयामि संसर्वत्वात्मने ताम्बूलानि सर्वोपचार पूजां समर्पयामि अनया कृतपूजया रक्षाबन्धनस्तु प्रीणातु ॐ विश्वेत्तारे समनेषु प्रवास्याजा जगत्थमघवन्निन्द्रसन्ददे पारापदयत्पुरुषं वस्तवामणोश्य रथाय ऋषिबन्धवे बृहत्सामक्षत्रवृद्धवृष्टयं दृष्टभोजश्रुविनमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सगरेण रक्षा ॐ पूर्वोक्तैमङ्गलविशेषविशिष्टायां शुभदौ सङ्कल्पिता गणपतिनवग्रह पञ्चसूक्तपूर्वका भुवनेश्वरी बगलामुखी मदृका महाविद्याहरणाख्ये कर्मणि प्रधानगर्भस्थापनपूजनं च करिष्ये ॐ महीभ्योः प्रतिवेदनयमं यज्ञं निरीक्षणां युवतां नो भरीमुभिः अभिवस्त्रासवसरां यर्षाभिधेनो सुरघाः पूयमानाः अभिचन्द्राभत्तमेनो हिरण्याभ्यष्टानां दधनो देवसोमान् ओषधयस्तम्बरन्ते सोमेन सह राज्ञा यस्मै करोरि ब्राह्मणस्त्वं राजन् पारयामसि आकर्षेषु धामि पवित्रे वरिष्यते उक्तैर्यज्ञेषु वर्धते इमं मे गंगे यमुने सरस्वतशुरस्त्रिस्तोमकं सजलापरुष्णया अधिग्नया मृत्मधे गतस्तयार्चीकेये शृणुह्या सशोमया ॐ अश्वत्थेवो निषदनं पद्मेवो सरिष्कृता गोपायित्कीलासरजत्सरवधपूरुषं काण्डात् परोहं देवरुषः परुषः परि एकामो दूर्वे प्रतमसहस्रेण शतेन च हिरण्यनो वस्स हिरण्यहन्त्रकवान्नवाक्सेन हिरण्यवर्णः हिरण्ययात्मनयो मे अर्षद्या हिरण्यरामदव्यन्नमस्मै यो वां पुष्पं नेन पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमा वां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति गन्धद्वारान्तराधर्षाख्यपुष्टाङ्करीश्रीम् ईश्वरीं सर्वभूतानां तामिहो वह्मये श्रियम् ॐ अश्वत्थेवो निषदनं पद्मेवो सरिष्कृता गोपायित्कीलासरजत्सरवधपूरुषम् काण्डात् परोहं ते परुषः परुषः परि एवामो दूर्वे प्रथमसहस्रेण शतेन च ॐ समुद्राय मयुराहिन्धूनां पदये नमः नदे नवगुं सर्वाधां विद्ये दुहरा विश्वकर्मणे विश्वाहावत्यगुं हविः ॐ या फलिनीर्या अफला पुष्पायाश्च पुष्पीः बृहस्पतिप्रसूतास्तानो मुञ्छन्त्वगुंहसः पूर्णादरिविवरानरसोर्णा पुनरामदा हस्ते परिक्रीणावहारिषमोर्जगुं शरक्रतो अस्मिन् कलशे ॐ इमं मे
करणश्वधेहमद्याच प्रलय वामवस्त्यनाथके तत्पायामि ब्रह्मणा वन्दमानस्तराशास्ते यजमानो हविर्भिः अहेडमानो वर्णेह गोभ्युर्जगं समानहाय प्रमोषीः ॐ भूर्भुवस्सुवः वर्णमावाहयामि स्थापयामि पूरयामि अस्मिन् कलशे ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परान् शृण्वन् नोतिभिः सेदसादनम् ॐ श्री क्षिप्रगणपतिमावाहयामि स्थापयामि पूरयामि ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा अभयाञ्जनेयस्वामिदेवमावाहयामि स्थापयामि पूरयामि ॐ भास्कराय विद्महे महद्युतिकाराय धीमहि तन्नो आदित्यः प्रचोदयात् आदित्यनवग्रहदेवताः आवाहयामि स्थापयामि पूरयामि ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् विरूपाक्षस्वामावाहयामि स्थापयामि पूरयामि कात्यायनाय विद्महे कलियुगाय धीमहि तन्नो दुर्गिः प्रचोदयात् दुर्गामावाहयामि स्थापयामि पूरयामि ओम इदं विष्णुरजक्तमेत्रेधान्यदेवनं समूढमस्त्यवागं सुरे श्रीमहाविष्णुमावाहयामि स्थापयामि पूरयामि ओम शक्तमवदनापनं तोयप्रधीरामनसावारवक्रदा अत्रासखाय सख्यानजाते भद्रेशां लक्ष्मीर्हिताधिवाति श्रीमहालक्ष्मीमावाहयामि स्थापयामि पूरयामि ओम ओम भूर्भुवस्सुवः श्री भुवनेश्वरी देवीमावाहयामि स्थापयामि पूरयामि ओम भूर्भुवस्सुवः श्री भगवती महाविद्यादेवीमावाहयामि स्थापयामि पूरयामि ओम भूर्भुवस्सुवः श्री नरदुर्गा महाविद्यामावाहयामि स्थापयामि पूजयामि ओम असनीते प्रदस्मादक्षः प्राणविहनोधेभवं योगश्यमसोजमच्चं तमलवदे हृदयाम स्वस्ति अमृतं वै प्राणामृतमाव प्राणादेवयथास्थानवह्वयते अस्मिन् कलशे क्षिप्रगणपति अभयान्वये स्वामी नवग्रह रुद्रा दुर्गा देवी श्री महाविष्णु लक्ष्मी सहिता भुवनेश्वरी बगलामुखे वर्गा महाविद्या देवताः आवाहयामि स्थापयामि पूजयामि स्थिरा भवन्तु सुमुखा भवन्तु सुप्रसन्ना भवन्तु स्थिरासनं कुर्वन्तु ध्यायामि ओम అందరూ కూడా మనసులో ఆ క్షిప్ర గణపతికి నమస్కారం చేసుకుంటూ ఉండండి ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परान् शृण्वन् नोतिभिः सेदसादनं శ్రీ క్షిప్ర గణపతయే నమః ఈ విధంగా హనుమంతుడికి నమస్కారం చేసుకోండి ఓం ఆంజనేయాయ విద్మహే వాయుపుత్రాయ ధీమహి తన్నో హనుమత్ ప్రచోదయాత్ అభయాంజనేయ స్వామినే నమః ఈ విధంగా శంకరుడికి పార్వతీదేవి కూడా నమస్కారం చేసుకోండి ओम कद्रुद्राय प्रजेतसे विभीषणाय नत्यसे भोते विष्णुतमगं हृदे गौरी विमाय सलिनाथक्षत्ये कवरी दिपदे सान्द्रश्वरी अष्टापदे नवदे भोवशी सहस्राक्षरा परमेभ्यो मन्नु गौरी रुद्राय नमः అదేవిధంగా విష్ణుమూర్తికి లక్ష్మీదేవికి నమస్కారం చేసుకోండి ఓం ఇదం విష్ణురజక్తమేత్రేధాన్యదేవనం సమూఢమస్త్యవాగం ధరే సక్తమవరద పునావరం దోయప్రథీరామనసావారవక్రదా అత్రాసఖాయ సఖ్యానజాతే భద్రేషాం లక్ష్మీర్భీతాధివాతి మహాలక్ష్మీ సహిత విష్ణుం ధ్యాయామి విష్ణవే నమః అదేవిధంగా ఆదిత్య నవగ్రహాలు కూడా నమస్కారం చేసుకోండి భాస్కరాయ విద్మహే మహద్యుతికరాయ ధీమహి తన్నో ఆదిత్యః ప్రచోదయాత్ ఆదిత్యాయ సోమాయ మంగళాయ బుధాయ గురు శుక్ర శనిభ్యశ్చరాహవే కేతవే నమః ఈ విధంగా భువనేశ్వరి అమ్మవారికి కూడా నమస్కారం చేసుకోండి ఉద్యర్థా సత్సమాధాం నిజతనజపానందగండాపరం సాముద్యన్మూలీంద్రనేత్రాం నివిధమనసత్కుండలాం పద్మగాంధీం हारक्रीरेयकाञ्चीं मणिनवलयाद्धरित्राम्बराढ्याम् अम्बाम्बाशाङ्कुशेष्टाभयवरकराम् अंबिकां तां नमामि श्रीभुवनेश्वर्यै नमः అదేవిధంగా ఆ బగలాంకి అమ్మవారికి కూడా నమస్కారం చేసుకోండి ఓం కుటిలానక సంయుక్తామదార్ఘోదితలోచనాం మలిరామోదవదనాం ప్రభాసురుషాధరాం సువర్ణకలశ ప్రఖ్యకరిణస్థలమండలాం దక్షిణావర్త సన్నాది
सूक्ष्ममध्यमसंयुतां ब्रह्मोरवद्मां तां कीलभूषणभूषितां वैरिजित्वा स्कन्धार्थं भजां बगलामुखीम् एवं ध्यायेत् महादेवीं बगलामेश्वरप्रदां श्रीबगलामुखी महाविद्यादेव्यै नमः देविका మనదుర్గా మహావిద్య అమ్మవారికి నమస్కారం చేసుకోండి. ఓం హేమ ప్రఖ్యామింద్రగణాం నమోలీం శంఖారిష్టాం హీహస్తాం త్రినేత్రాం హేమాభ్యస్థాం పీతవస్త్రాం ప్రసన్నాం దేవీం దుర్గాం దివ్యరూపాం నమామి. శ్రీమదుర్గా మహావిద్యాదేవ్యై నమః. ఫలశ్చనావాహితేభ్యः సర్వేభ్యో దేవేభ్యో నమః. ध्यायामि आवाहयामि रत्नसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकस्नानम् ॐ आपोहिष्ठामयोपवस्थान ऊर्जेन धाननात् महेरणाय चक्षुषे यो पश्यतमोरधस्तस्य मारयदेहनः वृषदेववादरः तस्मारङ्गमामगो यस्य क्षयादयन्वथा आपो जनयथा जनः. ॐ जातवेदसे सुमवामसोमवनाति यतो निदः दिवेदः सनः परुषभजदुर्गाणि विश्वानामेव सिन्धुं बलिनात्यग्निः तामग्निवर्णां तपसार्चनन्दें वैरोदनीं कल्पभयजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः. अग्नेत्वं पारयामप्यो अस्मान् स्वस्तिभिर्दुर्गाणि विश्वा पूष्कपृथिवी बहुलानभवे भवातोकायतनयायुधियोः विश्वारणो दुर्गः जातवेदस्मिन्धुं नरामातिरजातवर्षि अग्ने अग्निवन्मनदागणानो अस्माकं गोध्यविनादरूणां प्रजनादिधरुं सहमानमुग्रमग्निगुं भवेम परमात् सदस्थादो सनः परुषरदुर्गान् विश्वाक्षामद्देवो अनुतविदाप्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्छहोदानव्यष्टसत्सि स्वाञ्चानाग्ने जनमं विप्रयस्वास्मभ्यं च सौभगमानयस्व गोभिर्जिष्टमय्यनुषिक्तं तमेन्द्रविष्णोरणहन्तरेम नाकस्य कृष्णमभि संवसानो वैष्णवी लोकैहमादयन्तां कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्. कर्णस्थिता आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः. स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रम् ॐ अभिवस्त्रासुधराञ्जलशाभिधेनो सुदृढाः पूजमानाः अभिचन्द्राभद्रवेनो हिरण्याभ्यश्वान् भजनो देवसोमा इवं वस्त्राणि विवसावसाधे युवोरक्षित्रामन्तवोहदर्गाः अवादितमनुदानि विश्वर्तेन मित्रावरुणा भजेते. करहस्थिता आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः. वस्त्रयुग्मं समर्पयामि वस्त्रयुग्मधारणानन्तरं शुद्ध आचमनीयं समर्पयामि शुद्ध आचमनीयं समर्पयामि. उपवीतात् यज्ञोपवीतार्थे उपवीतार्थे अक्षरान् समर्पयामि. सुगन्धपरिमल द्रव्याणि समर्पयामि. ॐ सुमुखाय नमः. ॐ एकदन्ताय नमः. ॐ भगवाय नमः. करकटकाय नमः. लम्बोदराय नमः. ॐ विकटाय नमः. विघ्नराजाय नमः. गणाधिपाय नमः. धूमकेतवे नमः. गणाध्यक्षाय नमः. भारचन्द्राय नमः. ॐ गजाननाय नमः. वक्रतुण्डाय नमः. शूर्पकर्णाय नमः. ॐ हेरम्बाय नमः. स्कन्दपूर्वजाय नमः. श्रीमहागणाधिपतये नमः. ॐ सूर्याय नमः. ॐ चन्द्राय नमः. ॐ अङ्गारकाय नमः. बुधाय नमः. बृहस्पतये नमः. शुक्राय नमः. शनिश्चराय नमः. राहवे नमः. केतवे नमः. ॐ भवाय देवाय नमः. शर्वाय देवाय नमः. ईशानाय देवाय नमः. बृहस्पतये देवाय नमः. रुद्राय देवाय नमः. रुद्राय देवाय नमः. भीमाय देवाय नमः. महादेव देवाय नमः. ॐ भवस्य देवस्य वक्ये नमः. शर्वस्य देवस्य वक्ये नमः. ईशानस्य देवस्य वक्ये नमः. वसुदेव देवस्य वक्ये नमः. ॐ रुद्रस्य देवस्य वक्ये नमः. उग्रस्य देवस्य वक्ये नमः. देवस्य देवस्य वक्ये नमः. महादेव देवस्य वक्ये नमः. ॐ केशवाय नमः. नारायणाय नमः. माधवाय नमः. गोविन्दाय नमः. विष्णवे नमः. मधुसूदनाय नमः. त्रिविक्रमाय नमः. ॐ वामनाय नमः. श्रीधराय नमः. ऋषिकेशाय नमः. पद्मनाभाय नमः. दामोदराय नमः. संकर्षणाय नमः. ॐ वासुदेवाय नमः. प्रद्युम्नाय नमः. अनिरुद्धाय नमः. पुरुषोत्तमाय नमः. मधोक्षराय नमः. नारसिंहाय नमः. शिराय नमः. जनार्दनाय नमः. ॐ उपेन्द्राय नमः. हरये नमः. श्रीकृष्णाय नमः. ॐ प्रकृत्यै नमः. विकृत्यै नमः. विद्याय नमः. सर्वभूतहितपदाय नमः. श्रद्धाय नमः. विभूत्यै नमः. परमात्माय नमः. पद्मनाय पद्मलयाय नमः. विनिलयाय नमः.
श्री महालक्ष्म्यै नमः। ओम महामायाय नमः, महाविद्याय नमः, महायोगाय नमः, महत्कणाय नमः, माहेश्वराय नमः, कुमार्यै नमः, ब्रह्माण्यै नमः। ओम ब्रह्मरूपिण्यै नमः, वागीश्वर्यै नमः, योगिन्यै नमः, पूर्णसेविताय नमः, जयायै नमः, विनयाय नमः, कौमार्यै नमः, विलास्यै नमः, वारण्यै नमः। ओम ईश्वर्यै नमः, गुरुसंहार्यै नमः, कुलमार्गप्रदायिन्यै नमः, वैष्णव्यै नमः, शुभकार्यै नमः। ओम सुकुल्याय नमः, कुलपूजिताय नमः, कामान्वाय नमः, कामचाराय नमः, कामदेवप्रियाय नमः, नागिन्यै नमः, योगिनीरूपाय नमः, भूतेश्यै नमः, भूतनायिकाय नमः। ओम पद्मावत्यै नमः, पद्मनेत्राय नमः, प्रबुद्धाय नमः, सरस्वत्यै नमः, भूतले नमः, धेजले नमः, मायाय नमः, मातङ्गे नमः, भुवनेश्वरे नमः, श्री भुवनेश्वर्यै नमः। ओम ओम गगनाय नमः, विष्णुवनिताय नमः, विष्णुशङ्करभामिन्यै नमः, बहुलाय नमः, देवमात्रे नमः, महाविष्णुप्रस्मै नमः। ओम महामत्स्याय नमः, महाकूर्माय नमः, महावाराहरूपिण्ये नमः, नरसिंहप्रियाय नमः, रम्याय नमः। ओम वामनाय नमः, वटरूपिण्ये नमः, जामदग्न्यस्वरूपाय नमः, रामाय नमः, रामप्रभोजिताय नमः, कृष्णाय नमः, कवरदिन्ये नमः। ओम कृत्याय नमः, कलहाय नमः, विकारिण्ये नमः, बुद्धिरूपाय नमः, बुद्धिधाय बुद्धमायाय नमः। ओम बौद्धपाषाण्डखण्डिन्ये नमः, कलिरूपाय नमः, प्ररूपाय नमः, कलिर्गतिनाशनये नाशिन्ये नमः। ओम कोटिसूर्यप्रतीकाशाय नमः, कोटिकन्दर्पमोहिन्ये नमः, केवलाय नमः, कठिनाय नमः, काव्ये नमः, कलाय नमः, कैवल्यदायिन्ये नमः। ओम केशव्ये नमः, केशवाराध्याय नमः, किशोर्ये नमः, केशवस्तुत्यास्तुताय नमः, रुद्ररूपाय नमः। ओम रुद्रमूर्त्यै नमः, रुद्राय नमः, रुद्रदेवताय नमः, नक्षत्ररूपाय नमः। ओम नक्षत्राय नमः। ओम नक्षत्रेश प्रबोधिताय नमः, नक्षत्रेश प्रियाय नमः, नित्याय नमः, नक्षत्र परिवन्दिताय नमः, नागिन्ये नमः, नागजनन्ये नमः, नागराज प्रवन्दिताय नमः, नागेश्वर्ये नमः। ओम नागकन्याय नमः, नागर्ये नमः, नगात्मनाय नमः, नगराधि राजधनजाय नमः, नगराज प्रबोधिताय नमः, नवनीयाय नमः, नीरदाय नमः, पीताय नमः, श्यामाय नमः, सौन्दर्यकान्ये नमः, नक्ताय नमः, नीराय नमः, धनाय नमः, शुक्राय नमः। ओम श्वेताय नमः, सौभाग्यदायिने नमः, सुन्दर्ये नमः। ओम सौभगाय नमः, सौम्याय नमः, सुवर्णभाय नमः, स्वर्गदृप्रदाय नमः। ओम त्रिपुत्रासगत्यै नमः, ओम रेखाय नमः, शत्रुसंहारकान्ये नमः, भाविन्ये नमः। ओम मोहिन्ये नमः, ओम स्तम्भिन्ये नमः, मायाय नमः, शुभाय नमः। ओम रागद्वेषकर्ये नमः, रात्रे नमः, रौरवधंसकार्ये नमः, यक्षिणे नमः, सिद्धिगः निवहाय नमः। ओम सिद्धेशाय नमः, सिद्धिरूपिणे नमः, लङ्कापति ध्वंसकर्ये नमः, लङ्केशकुलिवन्दिताय नमः। ओम लङ्कनाथकुलहराय नमः, महारावण्यहारिण्ये नमः, देवताः सिद्धौकपूजिताय नमः, परमेश्वरे नमः। ओम परारूपाय नमः, परमाय नमः, परतन्त्रविनाशिने नमः, वरदाय नमः, वरदाराध्याय नमः, परायणाय नमः, वरदेशप्रियाय नमः, वीराय नमः, वीरभूषणभूषिताय नमः, वसुदाय नमः। ओम बहुदाय नमः, वाण्ये नमः, कर्मरूपाय नमः। ओम वरानाय नमः, बलुदाय नमः, कीटवसनाय नमः, कीटभूषणभूषिताय नमः। ओम वीरपुष्पप्रियाय नमः, वीरहाराय नमः, वीरस्वरूपिण्ये नमः, श्रीवराम्भीदेव्ये नमः। ओम गौर्ये नमः, पद्माय नमः, शच्ये नमः, मेधाय नमः, सावित्रे नमः, जयाय नमः, विनयाय नमः, कौमार्ये नमः, विलास्ये नमः। ओम ब्राह्म्ये नमः, माहेश्वरे नमः, कौमार्ये नमः, वाराह्ये नमः, वैष्णवे नमः। ओम इंद्राय नमः, चामुण्डायै नमः। कलहस्तेन आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः। नानाविधपरिमलपत्र पुष्पाणि समर्पयामि। मन्दारकुन्दकरवीरभङ्गपुष्पैस्तां देवी सुन्दरमहं परिपूरयामि। जातीयपावकलचम्पककेतकादिनानाविधानि कुसुमानि जतेऽर्पयामि। मालतीनकुलहेम पुष्पिकाकोदितारकरवीरकैतकैः हरिणिकानिकरिकर्णिकादिभिः पूरयामि जगदम्बदेवभुः। सहस्रनामाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः। नानाविधपरिमलपत्रपुष्पाणि समर्पयामि। धूपं वनस्पत्युपगैर्निर्गैर्नानागन्धैः सुसंयुतः आघ्रेश्वरवरेवानां धूपोऽयं प्रतिगृह्यताम्। सहस्रनामाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः। धूपमाघ्रापयामि। प्रत्यक्ष दीपं दर्शयामि, धूपदीपां शुद्ध आचमनीयं समर्पयामि। नैवेद्यम्
गायत्र्याभिः प्रोक्ष्या सत्यन्तर्तेन दर्शिञ्चाभिमृतमस्तमुदोऽस्त्रगमसि हरहस्तिन आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः कलहस्तिन आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः निवेदनं समर्पयामि ओम प्राणाय स्वाहा ओम पानाय स्वाहा ओम यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानमसि उत्तरापोषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि ताम्बूलम् पूगीफलैषकर्पूरैर्नागवल्लीदलैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यताम् हिरण्यगर्भगर्भस्थं हेमबीजं विभावसो अनन्तपुण्यफलम् अतः शान्तिं प्रयच्छ मे कलहस्थित आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः दक्षिणसहितं ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरम् आचमनीयं समर्पयामि नीराजनम् ओम राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय गुरुमहे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ट्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यामीष्यादु सार्वभौमः सार्वांशः आन्धातापरार्थादु पृथिव्ये समुद्रपर्यन्ताया एकरालिति तरः प्रेकृष्णो गोभिगीतो मरुतः परिवेष्टारो मरुत्तस्यामसङ्गृहे आविच्छिदस्य कामप्रियैर्विश्वे देवा सभासद इति अधैनं विष्णवे धरुर्निर्भवति यज्ञो वै विष्णुः यज्ञदेवान्तरः प्रतिष्ठति सोत्रजोहरि विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मीः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् वाग्देव्यै विद्महे सर्वसिद्ध्यै धीमहि तन्नो वाणी प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् ओम ह्रीं
धीमहि ओम ह्रीं तन्नो बगलाः प्रचोदयात् ओम दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् ओम भूपुत्रे विद्महे रामपत्न्यै धीमहि तन्नः सीता प्रचोदयात् ओम आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो न कर्मणा न प्रजया धनेन त्यागेनैके मृतत्तमानसो परेण नागन्नीनं गुहायां दिभ्राजनेन यतयो विशन्ति वेदान्तविज्ञानसनिश्चितार्थाः संन्यासयोगाभ्यदयश्रद्धदत्ताः ते ब्रह्मलोके दुपरान्तकाले परामृताः परिमुच्यन्ते सर्वे दक्रं दिपावं परमेष्टभोधं यत्पण्डरेकं परमध्यरग्रस्थम् तत्राविदक्रं गगनं विशोकस्तस्ते जलन्तस्तदुपासद्रव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतलीनस्य यः परस्त महेश्वरः कलशस्नावाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि पदे पदे या परिपूर्णकेभ्यः सत्योष्ममेधाभिधं ददाति तां सर्वपापक्षयहेतुभूतां प्रदक्षिणां देवनिदः करोमि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पापोऽहं तावकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी प्रदक्षिण नमस्कारान् समर्पयामि यस्य स्तुत्या रामो जन्म पूजा प्रियादिशो यूनं संपूर्णभाग्यात् सत्यो वन्दे नमच्छिलम् अंदर కూడా అనండి మంత్రహీనం క్రియాహీనం భక్తిహీనం పరమేశ్వరి యత్పూజితం మయాదేవి పరిపూర్ణం తదస్తుతే అనేన యథావిజ్ఞా ఆవాహనాది షోడశోపచార పూజయా భగవతి సర్వాత్మికా శ్రీ కలహస్థిల ఆవాహయ దేవతా ప్రియంతాం शिव गणेश भगवान की अभयान्जनेय स्वामी की भुवनेश्वरी माता की श्री बगलामुखी दुर्गा महाविद्या माता की ఈ విధంగా మనము గణపతి పూజ కర్మణ పుణ్యాహ వాచనము రక్షాబంధనము చేసుకున్న తర్వాత కలహ స్థాపన చేసుకుని అందులో ఏదైతే హోమం చేస్తున్నామో ఆ అమ్మవారిని ఆ దేవతలందరినీ కూడా ఆవాహరించి మనము షోడశోపచార పూజ చేసుకున్నాము. ఇప్పుడు మనం హోమం చేసుకుంటాము. స్వస్తి.